ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। श्रीमद् भगवद् गीता। श्रीमद् भगवद् गीता। अथ द्वादशोऽध्यायः। अथ द्वादशोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। एवं सततयुक्ताये। एवं सततयुक्ताये। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्तं। ये चाप्यक्षरमव्यक्तं। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः। श्री भगवानुवाच। श्री भगवानुवाच। मय्या वेश्य मनो येमान्। मय्या वेश्य मनो येमान्। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। श्रद्धया परयोपेतास्। श्रद्धया परयोपेतास्। ते मे युक्ततमा मताः। ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम्। ये त्वक्षरमनिर्देश्यम्। अव्यक्तं पर्युपासते। अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यञ्च। सर्वत्र गमचिन्त्यञ्च। कूटस्थमचलं ध्रुवम्। कूटस्थमचलं ध्रुवम्। सन्नियं मेन्द्रियग्रामम्। सन्नियं मेन्द्रियग्रामम्। सर्वत्र समबुद्धयः। सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव। ते प्राप्नुवन्ति मामेव। सर्वभूतहिते रताः। सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम्। क्लेशोऽधिकतरस्तेषाम्। अव्यक्तासक्तचेतसाम्। अव्यक्तासक्तचेतसाम्। अव्यक्ता हि गतिर्दुःखम्। अव्यक्ता हि गतिर्दुःखम्। देहवद्भिरवाप्यते। देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि। ये तु सर्वाणि कर्माणि। मयि सन्न्यस्य मत्पराः। मयि सन्न्यस्य मत्पराः। अनन्येनैव योगेन। अनन्येनैव योगेन। मान्ध्यायन्त उपासते। मान्ध्यायन्त उपासते। तेषामहं समुद्धर्ता। तेषामहं समुद्धर्ता। मृत्युसंसारसागरात्। मृत्युसंसारसागरात्। भवामि न चिरात् पार्थ। भवामि न चिरात् पार्थ। मय्यावेशितचेतसाम्। मय्यावेशितचेतसाम्। मय्येव मन आधत्स्व। मय्येव मन आधत्स्व। मयि बुद्धिं निवेशय। मयि बुद्धिं निवेशय। निवसिष्यसि मय्येव। निवसिष्यसि मय्येव। अत ऊर्ध्वं न संशयः। अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं। अथ चित्तं समाधातुं। न शक्नोषि मयि स्थिरम्। न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततो। अभ्यासयोगेन ततो। मामिच्छाप्तुं धनञ्जय। मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि। अभ्यासेऽप्यसमर्थोऽसि। मत्कर्म परमो भव। मत्कर्म परमो भव। मदर्थमपि कर्माणि। मदर्थमपि कर्माणि। कुर्वन् सिद्धिमवाप्स्यसि। कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि। अथैतदप्यशक्तोऽसि। कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागन्। सर्वकर्मफलत्यागन्। ततः
कुरुयतात्मवान् ततः कुरुयतात्मवान् श्रेयो हि ज्ञानमभ्यासाज् श्रेयो हि ज्ञानमभ्यासाज् ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस् ज्ञानात् कर्मफलत्यागस् त्यागाच्छान्तिरनन्तरम् त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च मैत्रः करुण एव च निर्ममो निरहंकार निर्ममो निरहंकार समदुःख सुख क्षमी समदुःख सुख क्षमी संतुष्ट सततम् योगी संतुष्ट सततम् योगी यतात्मा दृढ निश्चयः यतात्मा दृढ निश्चयः मय्यर्पित मनो बुद्धिर् मय्यर्पित मनो बुद्धिर् यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर् हर्षामर्षभयोद्वेगैर् मुक्तो यः स च मे प्रियः मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः उदासीनो गतव्यथः सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभ परित्यागी शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च समशत्रौ च मित्रे च तथा मानापमानयोः तथा मानापमानयोः शीतोष्ण सुख दुःखेषु शीतोष्ण सुख दुःखेषु समसंग विवर्जितः समसंग विवर्जितः तुल्य निन्दा स्तुतिर्मौनी तुल्य निन्दा स्तुतिर्मौनी संतुष्टो येन केनचित् संतुष्टो येन केनचित् अनिकेतस् स्थिरमतिर् अनिकेतस्थिरमतिर् भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् यथोक्तं पर्युपासते यथोक्तं पर्युपासते श्रद्धधानामत्परमा श्रद्धधानामत्परमा भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम भक्तियोगो नाम द्वादशोऽध्यायः द्वादशोऽध्यायः हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः हरये नमः